भगवते वासुदेवाय पंचमहास्कंधः अथ सप्तदशोऽध्यायः। श्रीशुक उवाच तत्र भगवतः साक्षात् यज्ञलिंगस्य विष्णोर्विक्रमतो वामपादाङ्गुष्ठनख निर्भिन्नोर्ध्वाण्डकटाः विवरेणान्तः प्रविष्टा या बाह्यजलधारा तच्चरणपङ्कजा वने जनारुणकिञ्जलकोपरञ्जिताखिलजगदघ मलापहोपस्पर्शनामला साक्षाद्भगवत्पदीत्यनुपलक्षितवचोऽभिधीयमानातिमहता कालेन युगसहस्रोपलक्षणेन दिवो मूर्धन्यवततार यत्तद्विष्णुपदमाहुः यत्र हवाव वीरव्रत औत्तानपादिः परमभागवतोऽस्मत्कुलदेवताचरणारविन्दोदकमिति या मनुसवनमुत्कृष्यमाण भगवद्भक्तियोगेन दृढं क्लिद्यमानान्तर्हृदय औत्कण्ठ्य विवसा मीलितलोचन युगलकुड्मल विगलितामल बाष्पकलयाभिव्यज्यमान रोमपुलक कुलकोधुनापि परमादरेण शिरसा बिभर्ति। ततः सप्तरसयस्तत्प्रभावाभिज्ञा यां ननु तपस आत्यन्तिकी सिद्धिरेतावती भगवति सर्वात्मनि वासुदेवेनुपरत भक्तियोगलाभेनैवोपेक्षितान्यार्थात्मगतयो मुक्तिमिवागतां मुमुक्षव इव सबहुमानमद्यापि जटाजूटैरुद्वहन्ति। ततोऽनेकसहस्रकोटिविमानानीक सङ्कुलदेवयानेनावतरन्तीन्दुमण्डलमावार्य ब्रह्मसदने निपतति। तत्र चतुर्धा भिद्यमाना चतुर्भिर्नामभिश्चतुर्दिशमभिस्पन्दन्ति नदनदीपतिमेवाभिनिविशति सीतालकनन्दा चक्षुर्भद्रेति। सीता तु ब्रह्मसदनात् केसराचलादिगिरिशिखरेभ्यो दोधः प्रस्रवन्ति गन्धमादनमूर्धसु पतित्वान्तरेण भद्रास्ववरसं प्राच्यां दिशि क्षारसमुद्रमभिप्रविशति। एवं माल्यवच्छिखरान्निष्पतन्ति ततोऽनुपरतवेगाकेतुमालमभिचक्षुः प्रतीज्यां दिशि सरित्पतिं प्रविशति। भद्राचोत्तरतो मेरुशिरसो निपतिता गिरिशिखराद् गिरिशिखरमतिहाय शृङ्गवतः शृङ्गादवस्यन्दमाना उत्तरांस्तु कुरु नभित उदीच्यां दिशि जलधिमभिप्रविशति। तथैवालकनन्दा दक्षिणेन
ब्रह्मसदनात् बहूनि गिरिकूटान्यतिक्रम्य हेमकूटात् धैमकूटान्यतिरभसतर रंघसा लुठयन्ति भारतमभिवरसं दक्षिणस्यां दिशि जलधिमभिप्रविशति यस्यां स्नानार्थं चागच्छतः पुंसः पदे पदे स्वमेधराजसूयादीनां फलं न दुर्लभमिति अन्ये च नदा नद्यश्च वर्षे वर्षे सन्ति बहुशो मेर्वादिगिरिदुहितरः शतशः तत्रापि भारतमेव वर्षं कर्मक्षेत्रमन्यान्यष्टवर्षाणि स्वर्गिणां पुण्यशेषोपभोगस्थानानि भौमानि स्वर्गपदानि व्यपदिशन्ति एषु पुरुषाणामयुतपुरुषायुर्वर्षाणां देवकल्पानां नागायुतप्राणानां वज्रसंघनन बलवयोमोद प्रमुदितमहासौरत मिथुनव्यवायापवर्गवर्षधृतैकगर्भकलत्राणां तत्र तु त्रेतायुगसमः कालो वर्तते यत्र हा देवपतयः स्वैः स्वैर्गणनायकैर्विहितमहार्हणाः सर्वर्तुकुसुमस्तबकफलकिसलय श्रिया नम्यमान विटपलता विटपिभिरुपशुम्भमान रुचिरकाननाश्रमायतन वर्षगिरिद्रोणीषु तथा चामलजलाशयेषु विकच विविध नववनरुहामोद मुदित राजहंस जलकुक्कुटकारण्डव सारसचक्रवाकादिभिर्मधुकर निकराकृति भिरुपकूजितेषु जलक्रीडादिभिर्विचित्रविनोदैः सुललितसुरसुन्दरीणां कामकलिलविलासहास लीलावलोकाकृष्टमनोदृष्टयः स्वैरं विहरन्ति नवस्वपि वर्षेषु भगवान् नारायणो महापुरुषः पुरुषाणां तदनुग्रहायात्मतत्त्वव्यूहेनात्मनाद्यापि सन्निधीयते इलावृते तु भगवान् भव एक एव पुमान् न ह्यन्यस्तत्रापरो निर्विशति भवान्याः शापनिमित्तज्ञो यत्प्रवेक्ष्यतः स्त्रीभावस्तत्पश्चाद् वक्ष्यामि भवानीनाथैः स्त्रीगणार्बुदसहस्रैरवरुध्यमानो भगवतश्चतुर्मूर्तेर्महापुरुषस्य तुरीयां तामसीं मूर्तिं प्रकृतिमात्मनः सङ्कर्षणसंज्ञामात्मसमाधिरूपेण सन्निधाप्यैतदभिगृणन् भव उपधावति श्रीभगवानुवाच ॐ नमो भगवते महापुरुषाय
सर्वगुण संख्यानायानंतायाव्यक्ताय नमः इति। भजे भजन्यारणपादपङ्कजं भगस्य कृष्णस्य परं परायणं भक्तेश्वलं भावितभूतभावनं भवापहं त्वा भवभावमीश्वरम्। नयस्य माया गुणचित्तवृत्तिभिर्निरीक्षतो ह्यण्वपि दृष्टिरज्यते ईशे यथा नोचितमन्युरङ्घसां कस्तं न मन्येत जिगीषुरात्मनः। असदृशो यः प्रतिभाति मायया क्षीबेव मध्वासवताम्रलोचनः न नागवध्वोर्हन ईशिरे ह्रिया यत्पादयोः स्पर्शनधर्षितेन्द्रियाः। यमाहुरस्य स्थितिजन्मसंयमं त्रिभिर्विहीनं यमनन्तमृषयः न वेदसिद्धार्थमिव क्वचित् स्थितं भूमण्डलं मूर्धसहस्रधामसु। यस्याद्य आसीत् गुणविग्रहो महान् विज्ञानधिष्ण्यो भगवान् जह किल यत्सम्भवोऽहं त्रिवृता स्वतेजसा वैकारिकं तामसमैन्द्रियं सृजे। एते वयं यस्य वशे महात्मनः स्थिताः शकुन्ता इव सूत्रयन्त्रिताः महानहं वै कृततामसेन्द्रियाः सृजाम सर्वे यदनुग्रहादिदं। यन्निर्मितां कर्ह्यपि कर्म पर्वणीं मायां जनोऽयं गुणसर्गमोहितः न वेदनिस्तारणयोगमञ्जसा तस्मै नमस्ते विलयोदयात्मने। ॐ जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे सप्तदशोऽध्यायः श्रीकृष्णार्पणमस्तु।